लघुन्यास भागमूरु अस्य श्रीरुद्रस्य प्रश्नस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्स एष रुद्रो देवता अग्निक्रतुचरमायामिष्टकायागुं रुद्रजपारायणे विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्रीच्छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ परमेष्ठी ऋषिः आवाहितदेवताप्रीत्यर्थे रुद्रजपपारायणे विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्या नम दर्शपूर्णमात्म तर्जनी नम चातुर्मात्म मध्यमा नम निरूपशुबंधात्मने अनाभ्या नम ज्योतिषोत्म कनिष्ठिभ्यात्म करतलकरपृष्ठाभ्या नम अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कवचाय हुं ज्योतिष्टोमात्मने नेत्रयाय वौषट् सर्वक्रत्वात्मने अस्त्राय फट् भूर्भुवःसुवरोमिति दिग्बन्धः ध्यानम् आपातालनभःस्थलान्तभुवनब्रह्माण्डमा विस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दा का कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रिक्षा रुद्राक्षभूषाः प्रणतभयहरा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम् शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णञ्चिदानन्दं सदा शिवमहं भजे